श्रीवेदपुरुषाय नमः। हरिः ॐ। जुञ्जानः प्रथमं मनस्तत्त्वाय सविता धियः अग्नेर्ज्योतिर्नेचाज्य पृथिव्या अध्या भरत जुक्तेन मनसा वयं देवस्य सवितुः सवे स्वर्गाय शक्त्या जुक्त्वा सविता देवान् स्वर्जतो धिया दिवं बृहज्योतिः करिष्यतः सविता प्रसुवातीतान्न जुञ्जते मन उत जुञ्जते धियो विपरा विपरस्य बृहतो विपश्चितः विहोत्तरा दधे वयुना विदेक इन्नमहि देवस्य सवितुः परिष्टुतिः जुजेवां ब्रह्मपूर्व्यन्नमो धर्विश्लोक एतुपथ्ये वसूरेः शृण्वन्त विश्वे अमृतस्य पुतरा आये धामानि दिव्यानि तस्थुः जस्य प्रयाणमन्नवन्य इदियर्देव देवस्य महिमा नमोजसा जहा पार्थिवान् विममे स एतशो रजा गुंसि देवः सविता महितवना देवसवितः परशुभजज्ञं परशुभजज्ञपतिं भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातवाचस्पतिर्वाचन्नः स्वदतु इमन्नो देवसवितर्जज्ञं परणय देवाव्यग्गुं सखिविदग्गुं सत्तराजितं धनजितग्गुसवर्जितं रेचास्तोमग्गुं समर्थय गायत्रे नरथान्तरं बृहद्गायत्रवर्तनि स्वाहा देवस्य तवा सवितुः परसवे सविनोर्वा हुभ्याम् ऊषणो हस्ताभ्याम् आददे गायत्रेण छन्दसां गिरसवत् पृथिव्याः सधस्थादग्निं पुरेक्षमाङ्गिरसवदा भारत्रयिष्टुभे नच्छन्दसाङ्गिरसवत अभ्रीरसीनार्जसितवय वयमग्निगुं शके मखनितुगुं सधस्थ आ जागते नच्छन्दसाङ्गिरसवत हस्त आधाय सविता बिभ्रदभृगुं हिरण्ययीम् अग्नेर्ज्योतिर्नेचाज्य पृथिव्या अध्या भरदानुष्टुभे नच्छन्दसाङ्गिरसवत परतोर्तं वाजिन्नाद्रववरिष्ठ मनुसंवतं दिविते जन्म परममन्तरिक्षे तव नाभिः पृथिव्या मधियो निरित जुञ्जाथा गुम्रासभञ्जुवमस्मिन्यामे वृखण्वसु अग्निं भरन्तमसमयुं जोगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये परतोर्वन्यस्यवकरा मन्नशस्तिर्दर्श्य गणपतियं मयो भूरेः अर्वान्तरिक्षं व्रीहि सवस्ति गव्योतिरभय निकृण्वन्पूषण सयुजा सह पृथिव्याः सधस्थादग्निं पुरेक्षमङ्गिरसवदा
भराग्निं पुरेख्यमाङ्गिरसवदच्छे मोग्निं पुरेख्यमाङ्गिरसवद्भारिख्यामः अन्वग्निरुखसामग्रमख्यदन्वहा निप्रथमो जातवेदाः अनुसोर्जस्य पुरतराचारशमीननुद्या वा पृथिवी आततन्थ आगत्य वाज्यध्वानग्ं सर्वामृधो विधुनुते अग्निग्ं साधस्थे महति चक्षुषा निचिकीखते आकरम्यवाजिन् पृथिवी मग्निमिच्छारुचात्वम् भूम्यावृतवायनो ब्रूहि जताः खने मतं वयम् द्यौस्ते पृष्ठं पृथिवी सधस्थमात्मान्तरिक्षगुं समुद्रो जोनिः विख्याय चक्षुषा त्वमभितिष्ठ प्रेतन्यताः उत्क्राममहते सौभगायास्मा दास्थानाद्रविणोदावाजिन्न वयगुष्यामसुमतौ पृथिव्या अग्निं खनन्त उपस्थे अस्याः उदकरमिद्रविणोदावाज्यर्वाकाः सुलोकगुं सुकृतं पृथिव्याम् ततः खने मसुपरति कमग्निगुसवोरुहाणा अधिना कमुत्तमम् आत्वा जिघर्मि मनसा घृतेन प्रतीक्षयन्तं भुवनानि विश्वा पृथुन्तिरश्चाभयसा बृहन्तं व्यतिष्ठमन्नैरभसन्दर्शानम् अविश्वतः परत्यञ्चञ्जिघर्म्य रक्षसा मनसा तज्जुखेत मर्जसरी स्पृहयद्वर्णो अग्निर्नाभिमृशे तन्वा जर्भुराणः परिवाजपतिः कविरग्निरेहव्यान्यक्रमीत दधद्रत्नानि दाशुखे परित्वाग्ने पुरं वयं विपरग्गुं सहस्य धीमहि धृखद्वर्णं दिवे दिवे हन्तारं भङ्गुरावताम् त्वमग्ने दियोभ्यस्त्वमाशुषक्षाणिस्त्वमद्भ्यस्त्वमश्मानस्पारे त्वं वनेभ्यस्त्वमोखधेभ्यस्त्वन्दरेणान्ध्रेपते जायसे शुचिः देवस्य तवा सवितुः परसवेशविनर्बाहुभ्यां पूषणो हस्ताभ्याम् पृथिव्याः सधस्थादग्निं पुरेख्यमाङ्गिरसवत्खनामि ज्योतिष्मन्तन्तवाग्ने सुप्रतीकमजसरेण भानुना दीध्यतम् शिवं प्रजाभ्यो हिग्गुं सन्तं पृथिव्याः सधस्थादग्निं पुरेख्यमङ्गिरसवत्खनामः अपां पृष्ठमसिजो निरग्नेः समुद्रमभितः पिन्वमानम् वर्धमानो महा आचपुःकरे दिवो मात्रया वरिम्मणा परथस्व शर्मचस्थो वर्मचस्थोच्छिद्रे बहुले उभे व्यचसवती संवसाथामृतमग्निं पुरेख्यम् संवसाथागुसवर्विदा समीची उरसात्मना अग्निमान्तर्भर्घयन्ति ज्योतिष्मन् तमजसरमित पुरीख्य विश्वभरा अथर्वात्वा प्रथमो
निरमन्थदग्ने त्वामग्ने पुष्करादधियाथर्वा निरमन्थत मूर्धनो विषवसि यव्वाघतः तमुत्वा दध्यङ्रेखिः पुतर ईधे अथर्वणः व्रतरहणं पुरन्दरं तमुत्वा पाथ्य वृखा समीधे दस्युहन्तमं धनञ्जयगुं रणे रणे सीतहोतः सव उलोके चिकितवान् सादय जज्ञगुं सुकृतस्य जोनौ देवावीर्देवान् हविखा जजास्यग्ने बृहद्यजमाने वयोधाः निहोता होत्तरे खदने विदानस्त्वेको दीदिवा असदत्सु दक्षः अदब्धव्रतपरामातृवसिष्ठः सहसरं भरः शुचिजिह्वो अग्निः सद्गुं सीतसवमहा अशिशोचसव देववीतमः विधूममग्ने अरुखं मियेधिया श्रेजपराशस्तदरे शतम् अपो देवी रूपश्रेजमधुमती रयक्ष्माय प्रजाभ्यः तासामास्थानादुज्जिहत मोखधयः सुपिप्पलाः सन्ते वायुर्मातरिषवा दधातोत्तानाय हृदयं जद्विकस्तम् जो देवानां चरसि प्राणथेन कसमै देवभखडस्तु तुभ्यम् सुजातो ज्योतिघा सह शर्मवरूथमा सदत्स्वः वासो अग्ने विश्वरूपगुं संव्ययसवविभावसो उदुतिष्ठसवध्वरावानो देव्या धिया दृशे च भासा बृहता शोषकवनिराग्ने जाहि सुषस्तिभिः ऊर्ध्व ऊखुण ऊतये तिष्ठा देवो न सविता ऊर्ध्व वाजस्य सनिता जदञ्जिभिर्वा गद्भिर्विह्वयामहे सजातो गर्भो अशिरो दस्योरग्ने चारुर्विभेत ओखधीखु चित्राः शिशुः परितमागुस्यक्तून् प्रमातृभ्यो अधिकनिकरदद्गाः स्थिरो भव बीडवङ्ग आशुर्भव वाज्यर्वन्न प्रेथुर्भव सुखदस्तवामग्नेः पुरीखवाहनः शिवो भव प्रजाभ्यो मानुखेभ्यस्त्वमङ्गिरः माद्या वा पृथिवी अभिशोचीर्मान्तरिक्षं वनस्पतीन्न प्रयितवाजी कनिकरदन्नानदद्रा सभः पत्वा भरन्नग्निं पुरेक्ष्यं पाद्यायुखः पुरा वरेखाग्निं वरेखणं भरन्नपाङ्गर्भगुं समुद्रियम् अग्न आयाहिवीतये रेतगुं सत्यं रेतगुं सत्यमग्निं पुरेक्ष्यमङ्गिरसवद्भरामः ओखधयः प्रतिमो दध्वमग्निमेतगुं शिवमायन्तमभ्यतरजुक्माः व्यस्यन् विषवा अनिरा अमीवा निखीदन्न अपदुर्मतिञ्जहि ओखधयः प्रतिगृह्णीत पुष्पवतीः सुपिप्पलाः
अयं वो गर्भ ऋतवीयाः परतनग्गुं सधस्थमा सदत विपाजसा पृथुना शोषुचानोपाधसवद्विखो रक्षसो अमीवाः सुशर्मणो बृहतः शर्मणि स्यामग्नेरहग्गुं सुहवस्य परणीतौ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षया यजिन्वथ आपो जनयथा च नः मित्रः सग्गुं सृज्य पृथिवीं भूमिं सज्य तिखासः सुजातं जातवेदसमयक्ष्मायत्वा सग्गुं सृजामि प्रजाभ्यः रुद्राः सग्गुं सृज्य पृथिवीं बृहज्योतिः समीधिरे तेखां भानुराजसर इच्छुकरो देवे खुरोचते सग्गुं स्रष्टां वसुभिरुद्रैर्धीरैः कर्मण्यां मृदं हस्ताभ्यां मृद्वीं कृत्वा सिनीवाली कृणोतु ताम् सिनीवाली सुखपर्दा सुकुरीरासवौपशा सा तुभ्यमदिते मह्योखान् दधातु हस्तयोः उखान् कृणोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं जथोपस्थे साग्निं बिभर्तु गर्भ आ महस्य शिरोसि वसवस्तवा कृण्वन्तु गायत्रेण छन्दसां गिरसवध्रुवासि पृथिव्यसिधा रयामयि परजा गुम्रायस्पोखं गौपतियज्ञुं सुवीर्जग्गुं सजातान्यजमानाय रुद्रास्तवा कृण्वन्तु त्रैष्टुभेन छन्दसाङ्गिरसवध्रुवा स्यन्तरिक्षमसि धारय मयि परजा गुम्रायस्पोखं गौपतियज्ञुं सुवीर्जग्गुं सजातान्यजमानाय दित्यास्तवा कृण्वन्तु जागते न छन्दसाङ्गिरसवध्रुवा सिद्ध्यौरसि धारयामयि परजा गुम्रायस्पोखं गौपत्यग्गुं सुवीर्जग्गुं सजातान्यजमानाय विषवेत्तवा देवा वैशवा नराः कृण्वन्तवा नुष्टुभे न छन्दसां गिरसवध्रुवा सिदिशो सिधारयामयि परजा गुम्रायस्पोखं गौपतियज्ञुं सुवीर्जग्गुं सजातान्यजमानाय अदित्यैरासनास्य अदितिष्ठे बिलं गृह्णातु कृत्वा यसा मही मुखामृन्मयीन् जोनिमग्नये पुत्रेभ्यः परायच्छददितिः श्रपयानिति वसवस्तवा धूपयन्तु गायत्रे न छन्दसाङ्गिरसवद्रुद्रास्तवा धूपयन्तु त्रैष्टुभे न छन्दसाङ्गिरसवदादित्यास्तवा धूपयन्तु जागते न छन्दसाङ्गिरसवद्विषवेत्तवा देवा वैशवा नरा धूपयन्तवा नुष्टुभे न छन्दसाङ्गिरसवदिन्द्रस्त्वा धूपयतु वरुणस्त्वा धूपयतु विष्णुस्त्वा धूपयतु
अदितिष्ट्वा देवी विश्वा देव्यावती पृथिव्याः साधस्थे अंगिरसवत्खानतवा वट देवानान्तवा पत्नीर्देवीर्विश्वा देव्यावतीः पृथिव्याः साधस्थे अंगिरसवद्दधतूखे धिखणास्तवा देवीर्विश्वा देव्यावतीः पृथिव्याः साधस्थे अंगिरसवदभीन्धतामुखे वरुत्तरीष्टवा देवीर्विश्वा देव्यावतीः पृथिव्याः साधस्थे अंगिरसवत्स्रपयन्तूखे गणास्तवा देवीर्विश्वा देव्यावतीः पृथिव्याः साधस्थे अंगिरसवत्पचन्तूखे जनायस्तवाच्छिन्नपत्रा देवीर्विश्वा देव्यावतीः पृथिव्याः साधस्थे अंगिरसवत्पचन्तूखे मित्रस्य च रेखाणि धृतो वो देवस्य सानसे द्युम्मनञ्चितरश्रवस्तवम् देवस्त्वा सवितो द्वपतु सुपाणिः स्वङ्गुरिः सुबाहुरुतशक्त्या अव्यथमाना पृथिव्यामाशा दिशा आपृण उत्थाय बृहति भवोदुतिष्ठद्ध्रुवा त्वम् मित्रैतान्त उखां परिददाम्यभित्या एखामाभेदी वसवस्तवाच्छृन्दन्तो गायत्रे नच्छन्दसाङ्गिरसवद्रुद्रास्तवाच्छृन्दन् तुत्रैष्टुभे नच्छन्दसाङ्गिरसवदा द्वितीयास्तवाच्छृन्दन्तु जागते नच्छन्दसाङ्गिरसवद्विश्वे त्वा देवा वैश्वा नरा आच्छृन्दन्त्वा नुष्टुभे नच्छन्दसाङ्गिरसवत आकूतिमग्निं प्रयोजग्गुसवाहा मनो मेधामग्निं प्रयोजग्गुसवाहा चित्तं विज्ञातमग्निं प्रयोजग्गुसवाहा वाचो विधृतिमग्निं प्रयोजग्गुसवाहा प्रजापतये मनवे सवाहाग्नये वैश्वा नरा यसवाहा विषवो देवस्य नेतुर्मर्तो बुरीतसख्यम् विषवो राय एखुध्यतिद्युम्मनं व्रणीतपुखियसे सवाहा मासुभित्था मासुरिखोऽम्बधृषणवीराय सवसो अग्निश्चेदङ्कर्खियथः दृग्गुं हसवदेवी पृथिवीसवस्ताय आसुरी मायासवधया कृतासे जुष्टं देवेभ्य इदमस्तु हव्यमरिष्टात्वमु दिहि जज्ञे अस्मिन् ध्रुवन्नः सर्पीरा सुतिः प्रतनो होता वरेण्यः सहसस्पुतरो अद्भुतः परस्या अधिसंवतो वरा अभ्यातर जतराहमसमिता अव परमस्याः परावतो रोहितशव इहा गहि पुरीक्षः पुरप्रियोग्ने त्वन्तरा मृधः जदग्ने कानि कानि चिदाते दारूणि दध्मसि सर्वं तदस्तु ते घृतं तज्जुखसवजविष्ठ्य जदत्युपजिह्विका जद्वम्रो अतिसर्पति सर्वं तदस्तु ते घृतं तज्जुखसवजविष्ठ्य
अहरहर प्रयावं भरन्तोऽश्वा येव तिष्ठते घासमसमयि रायस्पोखेण समीखा मदन्तोऽग्ने माते प्रतिवेशा रिखाम नाभा पृथिव्याः समिधाने अग्नौ रायस्पोखाय बृहते हवामहे इरं मदं बृहदुक्थं जजत्रञ्जेत रमग्निं प्रेतना सुसासहिं जाहासेना अभियत्वरीराव्याधिनीरुगणा उत जेस्तेना जे चतुष्करास्तांस्ते अग्नेऽपि दधाम्यास्ये दग्गुष्ट्राभ्यां मलिं लोञ्जम्भियैस्तस्करा उत हनुभ्यागुस्तेनान् भगवस्तांस्तवङ्खा दशुखादितान्न जे जने खुमलिं लवस्तेन सस्तस्कराभ्वने जे कक्षे खवघायवस्तांस्ते दधामि जम्भयोः जो अस्मभ्यमरातीयाद्यश्च नो द्वेखते जनः निन्दाद्य अस्मान् धिप्साच्च सर्वन्तम् अस्मसा कुरु सग्गुं शीतं मे ब्रह्म सग्गुं शीतं वीर्यं बलं सग्गुं शीतं क्षतरं जिष्णुजस्य हमस्मि पुरोहितः उदेखां बाहु अतिरमुदवर्चो अथो बलं क्षीणोमि ब्रह्मणा मित्रानुन्नय मिषवा अहम् अन्नपतिर्नस्य नो देशनमि वस्य सुखमिणः प्रप्रदातारन्तारिख ऊर्जन्नो धेहि द्विपदे चतुःपदे हरिः ॐ